येषाम् पुरुषाणामेषामेषाम् पुरुषाणामेषामेषाम् पुरुषाणामेषाम् पशूनाम् पुरुषाणामेषाम् पशूनाम् येषाम् पशूनाम् मा पशूनामेषाम् पशूनाम् मा भेर्मा पशूनाम् मा भेः मा भेर्मा भेर्मारो अरो मा भेर्मारः मारो अरो मारो मो अरो मारो मो अरो मो एषामेषाम् मो अरो मो एषाम् मो एषामेषाम् मो एषाम् गिङ्गिमेषाम् मो एषाम् गिम् मो इति मो येषाम् गिङ्गिमेषामेषाम् किञ्चन गिमेषामेषाम् किञ्चन किञ्चन ममच्चन किञ्चन ममच्चन ममदे आममदित्या ममदे